स्फुरत्सहस्रारशिखातितीव्रम् सुदर्शनम् भास्करकोटितुल्यम् सुरद्विषाम् प्राणविनाशि विष्णोः चक्रम् सदाहम् शरणम् प्रपद्ये। विष्णोर्मुखोत्थानिलपूरितस्य यस्य ध्वनिर्दानवदर्पहन्ता तम् पाञ्चजन्यम् शशिकोटिशुभ्रम् शङ्खम् सदाहम् शरणम् प्रपद्ये। हिरण्मयीम् मेरुसमानसाराम् कौमोदकीम् दैत्यकुलैकहन्त्रीम् वैकुण्ठवामाग्रकराभिमृष्टाम् गदाम् सदाहम् शरणम् प्रपद्ये। रक्षोऽसुराणाम् कठिनोऽग्रकण्ठच्छेदक्षरशोणितदिग्धदारम् तम् नन्दकम् नाम हरेः प्रदीप्तम् खड्गम् सदाहम् शरणम् प्रपद्ये। यज्ञानिनादश्रवणात्सुराणाम् चेतांसि निर्मुक्त भयानि सद्यः भवन्ति दैत्याशि निबाणवर्षी शाङ्गम् सदाहम् शरणम् प्रपद्ये। इमम् हरेः पञ्चमहायुधानाम् स्तवम् पठेद्योऽनुदिनम् प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति।